नमस्कार। मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आप सभी विद्वज्जन सभी छात्र छात्राओं का स्वागत करता हूं। यदि आप मेरे चैनल पे पहली बार आए हैं तो मेरे चैनल को सब्सक्राइब लाइक कर लें, जिससे संस्कृत के सभी ग्रंथों का पंक्तिशः अध्ययन एवं विशिष्ट व्याख्यानों का आप श्रवण कर सकें, सुन सकें, उसका लाभ उठा सकें। संस्कृत के प्रचार प्रसार के लिए इस वीडियो को अधिक से अधिक आप शेयर करें, जिससे सभी संस्कृत अनुरागियों को इसका लाभ मिल सके। प्रातः स्मरणीय परम पूज्य गुरु जी का संस्कृत सौर्यम चैनल में हृदय से हार्दिक स्वागत एवं अभिनंदन करता हूँ। आइए गुरु जी के श्रीमुख से ग्रंथ का पंक्तिशः अध्ययन करें। धन्यवाद। स्मृतापि तरुणातपं करुणया हरन्ति नृणाम् अभङ्गुरतनुत्विषां वलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। सर्वेभ्यो नमः। पूर्वतनेषु दिवसेषु कार्यान्तरसमापत्तिवशात् पाठः नाभूत्। तदर्थं दुःखं प्रकटीकरोमि, क्षमां याचे। इतः परं वयं पश्यामः। एतावत्पर्यन्तं काव्यपदप्रवृत्तिनिमित्तं किं शब्दार्थयोर्व्यासक्तं वा प्रत्येकपर्याप्तं वा इति प्रश्नः कृतः। तस्य समाधानम् इदानीं वक्तव्यम्। काव्यत्वं शब्दार्थयोः उभयोः व्यासक्तं वा इति प्रथमः पक्षः। यथा द्वित्वं द्वयोः घटपटयोः व्यासज्य वर्तते। घटे द्वित्वं न पर्याप्तं, पटे एव वा न पर्याप्तं, किन्तु घटपटयोः उभयोः एव पर्याप्तिसम्बन्धेन वर्तते द्वित्वं। तथैव काव्यत्वमपि शब्दार्थयोः उभयोः एव पर्याप्तिसम्बन्धेन वर्तते। न केवलं शब्दे पर्याप्तं न वा केवलम् अर्थे पर्याप्तम् इति प्रथमः पक्षः। तत्र प्रथमे पक्षे दोषः दीयते ग्रन्थकारेण। नाद्यः शब्दार्थयोः व्यासज्यवृत्ति, शब्दार्थयोर्व्यासक्तं काव्यत्वम् इति वक्तुं न शक्यते। नाद्यः पक्षः समीचीनः। कुतः? एको न द्वौ इति व्यवहारस्य इव श्लोकवाक्यं न काव्यम् इति व्यवहारस्य आपत्तेः आपत्तिर्दीयते। एको न द्वौ इति व्यवहारः लोके वर्तते। वयं पश्यामः, घटः पटः इति वस्तुद्वयं घटपटौ द्वौ इति वयं ब्रूमः, परन्तु द्वित्वं कुत्र वर्तते? घटेपि वर्तते, पटेपि वर्तते। परन्तु घट द्वित्वनिरूपित अनुयोगिता या वर्तते, सा अनुयोगिता घटपट उभयत्वावच्छिन्ना, घटगत एकत्वावच्छिन्ना न, पटगत एकत्वावच्छिन्नापि न भवति। अतः एकत्वावच्छिन्ना इयम् अनुयोगिता न भवति, एकत्व अनवच्छिन्ना इयम् अनुयोगिता भवति। तस्मात् कारणात् एकत्व अनवच्छिन्ना अनुयोगिताक पर्याप्ति प्रतियोगित्वात् द्वित्वस्य एकः न द्वौ इति व्यवहारः लोके अस्ति। पुनः वदामि, घटपटौ द्वौ इति व्यवहारः अस्ति। अनेन व्यवहारेण द्वित्वं घटपटयोः सिद्ध्यति। द्वित्वं कुत्र वर्तते? घटेपि वर्तते, पटेपि वर्तते। तर्हि द्वित्वनिरूपित अनुयोगिता, द्वित्वनिरूपित अधिकरणता, तादृश अधिकरणतायाः अवच्छेदकः धर्मः कः? न घटत्वं घटगत एकत्वं वा, न पटत्वं पटगत एकत्वं वा,
किन्तु घटपट उभयत्वम् उभयगतद्वित्वं वा। अतः इयम् अनियोगिता एकत्व अनवच्छिन्नानुयोगिता। तस्मात् एकत्व अनवच्छिन्न अनियोगिताक पर्याप्ति प्रतियोगी भवति द्वित्वम्। अतः एकः न द्वौ इति व्यवहारः संभवति। घटपटौ न द्वौ इति व्यवहारस्तु न संभवति। घटपटौ तथैव अत्रापि श्लोकवाक्यं न काव्यम् इति व्यवहारः स्यात् इति आपत्तिः। आपत्तिः कथं? शब्दार्थौ काव्यं, काव्यत्वं शब्दे अर्थे उभयत्र व्यासक्तं यथा द्वित्वं घटपटयोर्व्यासक्तं तथैव काव्यत्वमपि शब्दार्थयोर्व्यासक्तम् इति पक्षः अङ्गीकृतः। श्लोकवाक्यं श्लोकवाक्यार्थः इति वस्तुद्वयं वर्तते। श्लोकवाक्यं शब्दविशेषः, श्लोकवाक्यार्थः अर्थविशेषः। शब्दविशेषे श्लोकवाक्ये, अर्थविशेषे श्लोकवाक्यार्थे काव्यत्वं व्यासज्य वर्तते चेत् काव्यत्वनिरूपित अनुयोगिता शब्दे अर्थे च श्लोकवाक्ये श्लोकवाक्यार्थे च अनुयोगितायाः अवच्छेदकः धर्मः कः? न श्लोकवाक्यगत एकत्वं न वा श्लोकवाक्यार्थगत एकत्वं, न श्लोकवाक्यत्वं न श्लोकवाक्यार्थत्वं, किन्तु श्लोकवाक्य श्लोकवाक्यार्थ उभयत्वम् अनुयोगितावच्छेदकं भवति। उभयत्वं च एकत्वभिन्नः धर्मः। तथा च इयमपि अनियोगिता एकत्व अनवच्छिन्ना अनुयोगिता भवति इति। एकत्व अनवच्छिन्न अनुयोगिता क पर्याप्ति प्रतियोगी भवति काव्यत्वम् इति कृत्वा यथा एको न द्वौ इति व्यवहारः प्रामाणिकः तथैव श्लोकवाक्यं न काव्यम् इति व्यवहारस्यापि प्रामाणिकत्वं स्यात् इति आक्षेपः। परन्तु एतादृशः व्यवहारः प्रामाणिकः इति शिष्टैः नाङ्गीक्रियते। श्लोकवाक्यं न काव्यं, वागर्थाविपसंपृक्तौ न वागर्थप्रतिपत्ते इति श्लोकः उच्यते। इदञ्च श्लोकवाक्यं काव्यं न भवति इति केनापि उच्यते वा? नोच्यते। अस्य व्यवहारस्य प्रामाणिकत्वं नेष्टं। परन्तु यदि काव्यत्वं शब्दार्थयोः व्यासज्य वर्तते इति पक्षः अङ्गीक्रियते चेत् अस्माभिः अकामैरपि श्लोकवाक्यं न काव्यम् इति व्यवहारस्य प्रामाणिकत्वम् एषितव्यं भवेत्। यथा एको न द्वौ इति व्यवहारस्य प्रामाणिकत्वं कथं? द्वित्वनिरूपित अनुयोगितायाः एकत्व अनवच्छिन्नत्वात् एकः न द्वौ इति व्यवहारः भवति। तथैव काव्यत्वनिरूपित अनुयोगितायाः अपि श्लोकवाक्यत्व अनवच्छिन्नत्वात् श्लोकवाक्यं न काव्यम् इति व्यवहारः अपि प्रामाणिकः स्यात्। अतः काव्यत्वस्य व्यासज्यवृत्तित्वपक्षः एतावता खण्डितः। इतः परं प्रत्येकपर्याप्तत्वम् इति पक्षः अङ्गीक्रियताम्। यथा घटत्वं वर्तते, घटत्वम् अस्मिन् घटेपि वर्तते तस्मिन् घटेपि वर्तते। जगति यावन्तः घटाः सन्ति तावत्सु घटेषु घटत्वं प्रत्येकं पर्याप्तिसम्बन्धेन वर्तते। अयं घटः अयं घटः अयं घटः इति एकैकां घटव्यक्तिमादाय घटपदेन व्यवहारः कर्तुं शक्यते। द्वित्वम् इव नास्ति घटत्वं। यथा द्वित्वं घटपटयोः उभयोः वर्तते, परन्तु घटः द्वौ पटः द्वौ इति व्यवहारः न सम्भवति। परन्तु घटत्वम् आदाय व्यवहारस्तु सम्भवति। घटत्वं रक्तघटेपि वर्तते पीतघटेपि वर्तते। अतः रक्तघटमादाय अपि रक्तघटो घटः वक्तुं शक्यते, पीतघटो घटः इत्यपि वक्तुं शक्यते। अस्तु, अतः घटत्वं प्रत्येकपर्याप्तं पूर्वमेव उक्तम्। एकत्वावच्छिन्नानुयोगिताकपर्याप्ति
प्रतियोगित्वम् इति पूर्वस्मिन्नेव पाठे अयं प्रत्येकपर्याप्तत्वं नाम किमिति उक्तम्। इदानीं काव्यत्वं यदि प्रत्येकपर्याप्तम् इति स्वीक्रियते तर्हि अपि दोषः। को दोषः? एकस्मिन् पद्ये काव्यद्वयव्यवहारापत्तेः। काव्यत्वं कुत्र वर्तते? प्रत्येकपर्याप्त्या काव्यत्वं कुत्र वर्तते इति वक्तव्यं। काव्यत्वं श्लोकवाक्ये वर्तते, श्लोकवाक्यार्थे च वर्तते इति वक्तव्यं। यथा घटत्वं रक्तघटे वर्तते, पीतघटे अपि वर्तते। व्यक्तिद्वयमस्ति, घटत्वम् एकं व्यक्तिद्वये वर्तते। तर्हि अत्र घटद्वयमस्ति इति व्यवहारः एव प्रामाणिकः। तथैव काव्यत्वं व्यक्तिद्वये वर्तते। श्लोकवाक्यात्मिकायामपि व्यक्तौ वर्तते काव्यत्वं, श्लोकवाक्यार्थात्मिकायामपि व्यक्तौ वर्तते काव्यत्वम् इति कृत्वा एकस्मिन् एव वाक्ये उच्चारिते व्यक्तिद्वयमादाय अत्र काव्यद्वयम् इति व्यवहारः प्रसज्येत। प्रसक्तश्च सः व्यवहारः प्रामाणिकः स्यात् इति अपरः द्वितीये पक्षे आक्षेपः। पुनः वदामि, काव्यत्वं यदि प्रत्येकपर्याप्तम् इति अङ्गीक्रियेत, यथा घटत्वं प्रत्येकपर्याप्तम्, एकमेव घटत्वं रक्तघटेपि वर्तते, पीतघटेपि वर्तते। व्यक्तिद्वये एकं घटत्वं वर्तते चेत् तत्र घटद्वयमत्र अस्ति इति व्यवहारः भवति। स च व्यवहारः प्रामाणिकः। घटः पीतघटः इति व्यक्तिद्वयं, घटौ वर्तेते, घटद्वयं वर्तते इति व्यवहारः प्रामाणिकः। तथैव अत्रापि काव्यत्वं श्लोकवाक्ये अपि पर्याप्तं, शब्देपि पर्याप्तं, अर्थेपि पर्याप्तं, श्लोकवाक्यार्थे अपि पर्याप्तं। व्यक्तिद्वये काव्यत्वम् अस्ति इति अङ्गीकुर्मश्चेत् अत्रापि एकस्मिन्नेव पद्ये अत्र काव्यद्वयं वर्तते इति व्यवहारः स्यात्, स च प्रामाणिकः स्यात्। परन्तु इदं केनापि शिष्टेन नेष्यते। इदं तावत् भरतमहर्षिम् आरभ्य मम्मटभट्टैरपि नेष्यते, जगन्नाथैः पण्डितराजेनापि नेष्यते, विश्वनाथेनापि नेष्यते, कविभिरपि कैश्चिदपि नेष्यते इदम्। अतः अनिष्टापत्तिः इदं कृतं। तस्मात् शब्दार्थयोः काव्यत्वपक्षे यदि काव्यत्वं व्यासज्यवृत्तिः व्यासज्य वर्तते शब्दार्थयोः इति पक्षः, तस्मिन्नपि पक्षे दोषः। प्रत्येकं पर्याप्त्या वर्तते काव्यत्वं, प्रत्येकपर्याप्तं शब्दे अर्थे च इति उच्यते चेत् तत्रापि दोषः। तस्मात् किमङ्गीकर्तव्यं, यथा वेदस्य लक्षणं, वेदाख्यस्य शास्त्रस्य लक्षणं, यथा पुराणस्य लक्षणं, तथैव काव्यलक्षणस्यापि शब्दनिष्ठतैव उचिता। वेदस्य किं लक्षणं? मन्त्रब्राह्मणात्मकशब्दराशिः वेदः, अपौरुषेयं वाक्यं वेदः इति शब्दराशिः वेदः, वाक्यं वेदः इति शब्दपरतया एव वेदादिशास्त्रस्य पुराणस्य च लक्षणानि शास्त्रेषु कृतानि सन्ति। तथैव काव्यस्यापि शब्दनिष्ठतैव उचिता इति एतावता शब्दार्थयोः उभयोः काव्यत्वं न वक्तव्यम् इति ग्रन्थकारेण निरूपितम्। अत्र तावत् मर्मप्रकाशकारैः महत्या आरभट्या प्रकाशकारमतस्य समर्थनं कृतं वर्तते। यदि पुनः इत्यारभ्य संक्षेपेण तदपि अहं वदामि। तेषां मर्मप्रकाशकाराणां मतस्य संक्षेपः कः इति। तैः उच्यते, चमत्कारी बोधजनकतावच्छेदकधर्मवत्वम् इदं लक्षणम् उच्यताम्। इदं लक्षणं सम्मतं पण्डितराजस्य।
चमत्कारी बोधजनक ज्ञानविषयत्वम् एतादृशज्ञानविषयत्वं यथा शब्दे वर्तते तथा अर्थेपि वर्तते। अतः उभयोरपि लक्ष्यत्वं काव्यप्रकाशकाराणाम् इष्टं। शब्दार्थयोः एव लक्ष्यत्वम्। अत्र लक्ष्यं न केवलं शब्दः, लक्ष्यं शब्दार्थौ उभौ काव्यप्रकाशकाराणां मते। किंच काव्यं पठितं, काव्यं श्रुतं, काव्यं बुद्धम् इत्यपि व्यवहारः वर्तते। काव्यं बुद्धं नाम शब्दः बुद्धः इति अर्थः नास्ति, काव्यार्थो बुद्धः इत्येव अर्थः। अतः व्यवहारः यथा काव्यं श्रुतम् अर्थो न ज्ञातः इत्यत्र श्रुतं काव्यम् इति व्यवहारबलात् काव्यपदस्य शक्तिः शब्दविशेषे साधिता पंडितराजैः। मर्मप्रकाशकारैः व्यवहारान्तरं प्रदर्श्यते काव्यं बुद्धम् इति। काव्यं बुद्धम् इति व्यवहारेण बोधविषयत्वं यत्र काव्ये उच्यते तत् काव्यं न शब्दरूपं किन्तु अर्थरूपम् इति मर्मप्रकाशकाराणाम् आशयः। अर्थः खलु बुध्यते, शब्दस्तु श्रूयते। अतः काव्यं बुद्धम् इत्यनेन बोधविषयत्वं कुत्र उच्यते? कस्मिन् शब्दरूपे काव्येन किन्तु अर्थरूपे काव्ये। अतः अर्थस्यापि काव्यशक्यत्वं काव्यपदशक्यत्वं सम्भवति। तस्मात् उभय शब्दार्थौ काव्यम् इत्यत्र कोऽपि विरोधो नास्ति। यद्यपि काव्यत्वं व्यासज्यवृत्ति वा प्रत्येकपर्याप्तं वा इति विकल्पे कृते तादृशविकल्प असहत्वं पंडितराजैः प्रदर्शितं, परन्तु अत्र मर्मप्रकाशकारैः उच्यते काव्यपदप्रवृत्तिनिमित्तं यत् काव्यत्वं तत् व्यासज्यवृत्ति अङ्गीक्रियताम्। उभयत्रैव वर्तते काव्यत्वं, किन्तु उभयत्र काव्यत्वस्य वर्तमानत्वे अपि भवदुक्ताया आपत्तिः एको न द्वौ इति व्यवहारस्य इव श्लोकवाक्यं न काव्यम् इति व्यवहारस्य आपत्तिः इति या आपत्तिः भवद्भिः प्रदर्शिता सा आपत्तिः नास्ति। कुतः नास्ति? लक्षणा अङ्गीक्रियते इत्युक्तमेतैः। लक्षणया अन्यतरस्मिन्नपि तत्त्वात् एको न त्वौ इतिवत् न तात न तदापत्तिः इति। यद्यपि काव्यत्वम् उभयत्रैव पर्याप्तं, परन्तु लक्षणया एकत्रैव अङ्गीक्रियते इति तैः कथं लक्षणा निर्वाह्या इति तु मर्मप्रकाशकारैः सम्यक् नोक्तम्। अतः एतेषां कः अभिप्रायः अस्माभिः ज्ञायते? काव्यत्वस्य व्यासज्यवृत्तित्वमेव स्वीकर्तव्यं। व्यासज्यवृत्तित्वे स्वीकृते अपि लक्षणया उभयत्रापि प्रत्येकपर्याप्ततयापि काव्यत्वस्य बाहुल्येन व्यवहारसत्वात् श्लोकवाक्यं न काव्यम् इति व्यवहारः न सम्भवति। यतः श्लोकवाक्ये अपि लक्षणया तत्रैव पर्याप्तिसम्बन्धेन काव्यत्वम् अङ्गीक्रियते इति एतेषां तात्पर्यम्। काव्यत्वम् उभयत्र पर्याप्तं यद्यपि तथापि श्लोकवाक्यं न काव्यम् इत्यादि व्यवहारः न सम्भवति। कुतः? श्लोकवाक्यं काव्यरूपे श्लोकवाक्ये अपि काव्यत्वं वर्तते, तत्रैव पर्याप्तिसम्बन्धेन तत्रापि काव्यत्वम् अङ्गीक्रियते। काव्यपदवाच्यत्वं तत्र लक्षणया अङ्गीक्रियते। काव्यपदवाच्यत्वम् इति न वक्तव्यं, काव्यपदबोध्यत्वं तत्र लक्षणया अङ्गीक्रियते, वाक्यमात्रेपि अङ्गीक्रियते इति तेषाम् अभिप्रायः ज्ञायते। परन्तु इदं सर्वं रसगङ्गाधरकाराणां मतं नास्ति। तैः मर्मप्रकाशकारैः काव्यप्रकाशस्य समर्थनं कथञ्चित् कर्तव्यम् इति तथा लिखितम्। इदानीं लक्षणे गुणालङ्कारादिनिवेशोऽपि न युक्तः इति रसगङ्गाधरपङ्क्तिः। काव्यप्रकाशकारैः अदोषौ सगुणौ सालङ्कारौ शब्दार्थौ काव्यं
इत्युक्तम् इति तेषां मतस्य अनुवादः एभिः कृतः। लक्षणे गुणालङ्कारनिवेशः यः कृतः अदोष सगुण सालङ्कार इति निवेशो यः कृतः सोऽपि नोचितः। कथं नोचितः तदेव इदानीं निरूप्यते। उदितं मण्डलं विधोः इति काव्ये दूती अभिसारिका विरहिण्यादि समुदीरिते अभिसरणविधिनिषेध जीवनाभावादिपरे गतोस्तमर्कः इत्यादौ च अव्याप्त्यापत्तेः इति। उदितं मण्डलं विधोः इति एकं काव्यं, गतोस्तमर्कः इति अपरं काव्यम् इति काव्यत्वेन इमे वाक्ये स्वीकृते रसगङ्गाधरकारैः इदम् अवधेयं। प्राचीनानां मते अत्र काव्यत्वं नास्ति, रसगङ्गाधरकारैः एव अत्र काव्यत्वम् अङ्गीकृतं। पूर्वमेव उक्तं, पुनः स्मारयामि। गतोस्तमर्कः भातीन्दुः यान्तिवासाय पक्षिणः इत्येवमादिकं काव्यं वार्तामेतत् प्रचक्षते इति भामहाचार्याणाम् अयं श्लोकः। येषु वाक्येषु काव्यत्वं प्राचीनैः नाङ्गीक्रियते गुणालङ्कारोपस्कृतत्वाभावात्। गुणालङ्कारोपस्कृतत्वाभावेपि चमत्कारानुभवे सति सहृदयसाक्षिके तत्र काव्यत्वम् एषितव्यम् इति नवीनानां पक्षः। रसगङ्गाधरकारैः अयमेव पक्षः स्वीक्रियते। अतः एव अव्याप्तिः प्रदर्शयितुं शक्यते। लक्षितावच्छेदकाक्रान्ते काव्यत्वविशिष्टे खलु अव्याप्तिः प्रदर्शयितुं शक्यते। उदितं मण्डलं विधोः इत्यत्र गुणः कोऽपि नास्ति, गतोस्तमर्कः इत्यत्र गुणः कोऽपि नास्ति, अलङ्कारोऽपि कोऽपि नास्ति। अर्कः हस्तङ्गतः इत्यत्र कोऽलङ्कारः, विधोः मण्डलमुदितम् इत्यत्र कोऽलङ्कारः। परन्तु अत्र चमत्कारः वर्तते इति चमत्कारं साधयितुं विशेषणं दीयते इति काव्ये दूती अभिसारिका विरहिण्यादि समुदीरिते। दूती उदितं मण्डलं विधोः इति कथयति चेत् इदानीं दौत्यां मया सन्दिष्टप्रकारं मेलनसमयः समागतः, गृहात् निष्क्रम्यताम् इत्यर्थः बुध्यते, व्यज्यते। अभिसारिका उदितं मण्डलं विधोः इति वदति चेत् एतावत्पर्यन्तं कथमपि मया प्राणाः धृताः, इतः परमहं प्राणान् धारयितुम् अप्रभुः इति तस्याः हृद्गतः भावः अभिव्यज्यते। विरहिणी कथयति चेदपि अयमेव भावः। अभिसारिकायाः वाक्ये तावत् शीघ्रमेव प्रियः आनेतव्यः इत्यपि भावः व्यज्यते। इति तैः समुदीरिते अभिसरण विधिनिषेध जीवनाभावादिपरे अभिसरणं कर्तव्यम्। अभिसरणविधिः अभिसरणनिषेधः मम जीवनम् इदानीं न सम्भवति इति जीवनाभावादिपरे। तथा एवमेव अनेकार्थव्यञ्जके गतोस्तमर्कः इत्यादौ काव्ये च अव्याप्त्यापत्तेः। सगुणयोः शब्दार्थयोः सालङ्कारयोः शब्दार्थयोः काव्यत्वे अत्र गुणाभाववति अलङ्काराभाववति शब्दे अर्थविशिष्टशब्दे अव्याप्तिः स्यात्। अस्तु अस्य काव्यत्वमेव नास्ति इति वक्तुं तु न शक्यते इति वदन्ति एते। न च इदम् अकाव्यम् इति शक्यं वदितुं। कुतः न शक्यते? तत्र प्रतिबन्धी उच्यते। काव्यतया पराभिमतस्यापि तथा वक्तुं शक्यत्वात्। त्वया उच्यते चेत् अहमपि वदामि। काव्यत्वेन तव यत् अभिमतं तस्य अकाव्यत्वं मया उच्यते। काव्यत्वेन मम यत् अभिमतं तस्य अकाव्यत्वं त्वया उच्यते चेत् काव्यत्वेन तव यत् अभिमतं तस्य अकाव्यत्वं मया उच्यते। काव्यत्वेन पराभिमतस्यापि तथा वक्तुं शक्यत्वात्। अत्र पूर्वपक्षिणः ब्रूयुः, नैव भोः, काव्यत्वेन ममाभिमतानि यानि वाक्यानि सन्ति, वागर्थाविव सम्पृक्तौ इत्यादीनि, तत्र चमत्कारः वर्तते, अत्र नास्ति इति वक्तुं न शक्यते। काव्यजीवितं चमत्कारित्वं च अविशिष्टमेव। जीवितं नाम काव्यत्वप्रयोजकम् इत्यर्थः। सामान्यशब्देभ्यः काव्यशब्दान्
यः पृथक् करोति धर्मः काव्यस्य काव्यत्वव्यवहारप्रयोजकः सः धर्मः काव्यजीवितभूतः धर्मः। काव्यत्वव्यवहारप्रयोजकः धर्मः एव काव्यजीवितभूतः धर्मः इति उच्यते। काव्यजीवितं यत् चमत्कारित्वम् इदं तावत् सम्यक् अवधेयम्। अत्र पण्डितराजैः काव्यजीवितत्वेन चमत्कारित्वं चमत्कारः उच्यते। काव्यजीवितं चमत्कारित्वं चमत्कारित्वं नाम चमत्कारः एव। काव्यजीवितं चमत्कारित्वं च अविशिष्टमेव समानमेव। यथा प्राचीनैः अभिमते काव्ये चमत्कारित्वम् अस्ति अङ्गीकुर्मः ओमिति, तथैव मदभिमते उदितं मण्डलं विधोः गतोस्तमर्कः इत्यादिष्वपि चमत्कारित्वम् अविशिष्टम् अस्त्येव। अतः अस्य अकाव्यत्वं वक्तुं न शक्यते। अतः गुणालङ्कारोपस्कृतशब्दार्थयोरेव काव्यत्वं, गुणालङ्कारविहीनयोः शब्दार्थयोः काव्यत्वं नास्ति इति नियमः न करणीयः। सहृदयहृदयसाक्षिकश्चेत् चमत्कारः तादृशचमत्कारव्यञ्जकशब्दे काव्यत्वम् अवश्यम् एषितव्यम् इति पण्डितराजानां मतं। काव्यजीवितं चमत्कारित्वं च अविशिष्टमेव। अतः गुणालङ्कारवैशिष्ट्यं काव्यत्वेन अभिमतशब्दे अर्थे वा न देयम् इति एतावत्पर्यन्तम् उक्तम्। इतः परं किं वदन्ति एते गुणत्व अलङ्कारत्वादेः अननुगमाच्च इति। वस्तुतः चमत्कारः खलु काव्यस्य काव्यत्वप्रयोजकः। अतः चमत्कारं घटकीकृत्य एव काव्यस्य लक्षणं वक्तव्यम्। इतरशब्देभ्यः काव्यशब्दं कः धर्मः व्यावर्तयति? चमत्काररूपः धर्मः। तं धर्मं घटकीकृत्य एव काव्यस्य लक्षणं निर्वक्तव्यं, न तु अप्रयोजकान् गुणालङ्कारादीन् धर्मान् घटकीकृत्य काव्यलक्षणं वक्तव्यम् इति एतावता उक्तम्। इतः परं शास्त्रीयं किञ्चित् दूषणम् उच्यते गुणत्व अलङ्कारत्वादेः अननुगमाच्च इति। अस्तु, भवता गुणस्य प्रवेशः कृतः लक्षणे, सगुणौ शब्दार्थौ काव्यम् इति उक्तम्। परन्तु सगुणौ शब्देन गुणस्य केन रूपेण प्रवेशः क्रियते? गुणत्वेन प्रवेशः क्रियते वा अन्य केनचित् रूपेण वा? गुणस्य गुणत्वेन प्रवेशः क्रियते वा? ओजस्त्वेन प्रवेशः क्रियते वा? माधुर्यत्वेन प्रवेशः क्रियते वा? प्रसादत्वेन प्रवेशः क्रियते वा? ओजस्त्वेन गुणस्य प्रवेशे कृते प्रसन्न शब्दार्थयोः काव्यत्वं न स्यात्, मधुरशब्दार्थयोः काव्यत्वं न स्यात्, माधुर्यव्यञ्जकशब्दार्थयोः काव्यत्वं न स्यात्। अतः गुणत्वेनैव प्रवेशः करणीयः। ओजस्त्वेन वा प्रसादत्वेन वा माधुर्यत्वेन वा गुणस्य प्रवेशः न सम्भवति। तथैव अलङ्कारप्रवेशोऽपि उपमात्वेन रूपकत्वेन न भवति, किन्तु अलङ्कारत्वेनैव कर्तव्यः। यतः उपमात्वेन अलङ्कारप्रवेशे उपमालङ्कारविशिष्टशब्दार्थयोरेव काव्यत्वं स्यात्, रूपकालङ्कारविशिष्टशब्दार्थयोः काव्यत्वं न स्यात्। अतः अलङ्कारत्वेनैव अलङ्कारस्य प्रवेशः करणीयः, गुणत्वेनैव गुणस्य प्रवेशः करणीयः। परन्तु अत्र एका महती आपत्तिः वर्तते। गुणत्वं किं? गुणत्वस्य निर्वचनं वक्तव्यं। किमिदं गुणत्वं नाम? किमिदम् अलङ्कारत्वं नाम? गुणत्वं न जातिः, अलङ्कारत्वं न जातिः। कुतः? अनुगतप्रतीत्यभावात्। तत्र एकाकारा प्रतीतिः, अनुगतप्रतीतिः पूर्वमेव उक्तम्। अयं बहुषु घटेषु विद्यमानेषु अयं घटः, अयमपि घटः, अयमपि घटः, अयमपि घटः इति एकधर्मप्रकारिका या बुद्धिः उदेति। घटत्वरूपधर्मप्रकारिका घटः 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 इति एकमेव धर्मं प्रकारीकृत्य काचित् बुद्धिः जायते बहुषु घटेषु विद्यमानेषु। सा अनुगता बुद्धिः, सः अनुगमः इति उच्यते। सः अनुगमः एकं धर्मं साधयति। परन्तु गुणेषु अयं यः अलङ्कारशास्त्रं न पठितवान् सः माधुर्यम् अनुभूय, परन्तु अनुभविता रसिकः अस्ति चेदपि माधुर्यम् अनुभूय, प्रसादम् अनुभूय
ओजः अनुभूय अयं गुणः अयं गुणः अयं गुणः इति नानुभवति। अत्र गुणः इति अनुभवः तस्य न जायते। तत्र माधुर्यानुभवः अत्यन्तं विलक्षणः, ओजोनुभवः सर्वथा तद्विलक्षणः, प्रसादानुभवश्च विलक्षणः। विलक्षणाः एव इमे अनुभवाः, न तु एकरूपाः। यथा घटानुभवः सर्वोपि एकरूपः, परन्तु गुणानुभवाः सर्वेपि भिन्नभिन्नाः। अतः तत्र सर्वत्र अनुगता बुद्धिः न जायते, अनुगतः अनुभवः न जायते गुणानुभवेषु। तस्मात् गुणानां गुणत्वेन अनुगमः न सम्भवति, गुणत्वस्य अनुगमकत्वं नास्ति। तथैव अलङ्कारत्वस्यापि अनुगमकत्वं नास्ति। अयमलङ्कारः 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 इति अस्माकं बुद्धिः न जायते। तदेव उच्यते ग्रन्थकारैः गुणत्व अलङ्कारत्वादेः अननुगमाच्च केन रूपेण लक्षणे प्रवेशः करणीयः। सगुणौ शब्दार्थौ काव्यम् इति उक्तं, परन्तु गुणवैशिष्ट्यं गुणस्य निवेशः प्रवेशः लक्षणे कृतः। केन रूपेण गुणस्य प्रवेशः? ओजस्त्वेन रूपेण न सम्भवति इति उक्तमेव, अतः गुणत्वेनैव वक्तव्यं। गुणत्वं तु अनुगमकं नास्ति, सर्वान् गुणान् सङ्गृह्णाति गुणत्वम् इति वक्तुं न शक्यते। अत्र मर्मप्रकाशकारैः अत्रापि किञ्चित् समाधानं दत्तं वर्तते। ननु काव्यधर्मत्वं रसधर्मत्वं वा गुणत्वम् इति। इदानीं केन रूपेण प्रवेशः गुणस्य? गुणत्वेन रूपेण। गुणत्वं च किं? गुणत्वं रसधर्मत्वरूपं, रसधर्मत्वेन गुणप्रवेशः। इदानीं माधुर्यमपि रसधर्मः, ओजोपि रसधर्मः, प्रसादोपि रसधर्मः। रसधर्मत्वेन गुणप्रवेशो भवतु, काव्यशोभाधायकत्वेन अलङ्कारप्रवेशो भवतु इति उच्यते तैः। अतः रसधर्मत्वम् इति सर्वेषां गुणानां सामान्यः कश्चित् धर्मः, एकः धर्मः। काव्यशोभाधायकत्वम् इति अनुगमकः कश्चित् अलङ्काराणां धर्मः। काव्यशोभाधायकत्वेन अलङ्काराणां प्रवेशो भवतु, रसधर्मत्वेन गुणानां प्रवेशो भवतु इति समाधानं तैः उच्यते। परन्तु इदं समाधानं रसचन्द्रिकाकारैः नेष्यते। कथं सम्भवति? काव्यशोभाधायकत्वं रसधर्मत्वम् इति उच्यते चेत् काव्यशोभाधायकत्वं रीतौ अपि वर्तते, रसधर्मत्वं रसत्वे अपि अस्ति। अतः रसधर्मत्वेन गुणानाम् एव सङ्ग्रहः भवति इति वक्तुं न शक्यते। रसधर्मत्वं रसत्वे अपि अस्ति, रसत्वम् अपि रसस्य धर्मः। अतः अतिप्रसक्तेन गुणेभ्यः अतिप्रसक्तेन रसधर्मत्वेन गुणसङ्ग्रहः न करणीयः, गुणानुगमः कर्तुं न शक्यते। तथैव अलङ्कारातिप्रसक्तेन काव्यशोभाधायकत्वेनापि अलङ्काराणाम् अनुगमः कर्तुं न शक्यते। तस्मात् गुणत्व अलङ्कारत्वादेः अननुगमाच्च गुणत्वालङ्कारत्वयोः गुण अलङ्कारनिवेशः लक्षणे नोचितः। तथैव दोषाभावनिवेशोऽपि अनुचितः, तत्रापि अनुगमः न सम्भवति इति अयं दोषः वर्तते एव। गुणत्व अलङ्कारत्व अदोषत्वादेः अननुगमात्, आदिपदेन अदोषत्वं ग्राह्यम्। इतः परं दोषाभावनिवेशे दोषः उच्यते पुनः। दुष्टं काव्यम् इति व्यवहारस्य बाधकं विना लाक्षणिकत्वायोगाच्च। लोके प्रामाणिकानां शिष्टानाम् अयं व्यवहारः वर्तते, इदं काव्यं दुष्टम् इति। इदानीम् इदं वाक्यं काव्ये दोषं विधत्ते। काव्यं दुष्टम् इति वाक्यं काव्ये दोषवत्वं विधत्ते, दोषविधानं क्रियते अनेन वाक्येन काव्ये। यदि भवता काव्यं दोषाभावघटितम् इति उच्यते चेत् तर्हि दोषाभाववति शब्दार्थयोः दोषविधानम् अनेन वाक्येन क्रियते।
तथा च इदं वाक्यम् अप्रामाणिकं स्यात्, बाधितं स्यात्। दोषाभाववति दोषविधानस्य करणात् इदं वाक्यं बाधितं स्यात्। अस्तु, अत्र मुख्यार्थबाधे सत्यपि लक्षणा अङ्गीक्रियताम्। दोषाभाववत्यपि दोषविधानात् अत्र लक्षणैव अङ्गीक्रियताम्। कथं लक्षणा इति इदानीं वक्तव्यं। काव्यपदस्य काव्याभासरूपवाक्यादौ अपि लक्षणा अङ्गीक्रियते। तत्रापि काव्यपदेन व्यवहारः इष्यते। वस्तुतः दोषाभाववत् शब्दार्थौ दोषाभाववन्तौ शब्दार्थौ एव काव्यं, परन्तु कुत्रचित् दोषवन्तौ अपि शब्दार्थौ अस्माभिः काव्यत्वेन स्वीक्रियते। काव्याभासः एव सः, परन्तु तत्रापि काव्यपदव्यवहार्यत्वम् अङ्गीक्रियते। अतः तत्र काव्यपदलक्षणा भवति। तत्र तादृशमेव काव्यं काव्यपदेन उद्दिश्य इदं काव्यं दुष्टम् इति व्यवहारः क्रियते। अतः इदं काव्यं दुष्टम् इति व्यवहारस्य उपपत्तये लक्षणा अङ्गीकर्तव्या। कैः? यैः काव्यलक्षणे दोषाभावः निवेश्यते। अत्रैव रसगङ्गाधरकारैः उच्यते, अयि भोः, दुष्टं काव्यम् इति व्यवहारस्य बाधकं विना लाक्षणिकत्व अयोगाच्च। यदि मन्मतानुसारेण त्वया अङ्गीक्रियते, रमणीयार्थप्रतिपादकः शब्दः काव्यम् इति अङ्गीक्रियते, तर्हि रमणीयार्थप्रतिपादकत्वविशिष्टशब्दस्य दोषाभावघटितत्वं नास्ति। अत्र मया दोषाभावः न निवेशितः। तस्मात् यदि सदोषोऽपि शब्दः रमणीयार्थप्रतिपादकः स्यात्, तर्हि मन्मते तत्र काव्यत्वम् आयाति। तस्य काव्यस्य दोषे सति इदं काव्यं दुष्टम् इति व्यवहारः अपि समुचितः एव भवति। अतः तत्र लक्षणापि नाङ्गीकरणीया। अतः दुष्टं काव्यम् इति व्यवहारस्य बाधकं विना, अत्र बाधकमेव नास्ति किञ्चित्। दुष्टं काव्यं मन्मते तु सम्भवति, तव मते दुष्टं काव्यम् इति व्यवहारः न सम्भवति, लक्षणा अङ्गीकरणीया भवति। मन्मते दुष्टं काव्यम् इति व्यवहारे बाधकमेव किमपि नास्ति। अतः तत्र लक्षणा अपि मया अङ्गीकरणीया न भवति। दुष्टं काव्यम् इति व्यवहारस्य बाधकं विना लाक्षणिकत्वायोगाच्च न च इतः परं। पुनः पूर्वपक्षिणाम् अभिप्रायः उच्यते। न यथा संयोगी एव वृक्षः संयोगाभाववान् अपि भवति। अव्याप्यवृत्तिनः केचित् पदार्थाः सन्ति, अव्याप्यवृत्तयः केचित् पदार्थाः सन्ति संयोगादयः। तथैव दोषः दोषाभावः अपि अव्याप्यवृत्ति भवेताम्। स्वाभावसमानाधिकरणः यः स एव अव्याप्यवृत्तिः इति उच्यते। यथा कश्चित् वृक्षरूपः अधिकरणः वर्तते, तत्र मूले विहङ्गमः वर्तते, तर्हि मूलावच्छेदेन विहङ्गमसंयोगी सः वृक्षः, स एक एव वृक्षः, स एव वृक्षः शाखावच्छेदेन विहङ्गमाभाववान्, विहङ्गमसंयोगाभाववान्। तत्र संयोगः नास्ति। एकत्र संयोगः अस्ति, अपरत्र संयोगः नास्ति। अतः अंशभेदेन किञ्चिदंशावच्छेदेन संयोगः वर्तते, किञ्चिदंशावच्छेदेन संयोगः नास्ति इति कृत्वा संयोगः अव्याप्यवृत्तिः। अधिकरणं व्याप्य न वर्तते, अतः अव्याप्यवृत्तिः इति उच्यते। संयोगाभावोऽपि अधिकरणं वृक्षं व्याप्य न वर्तते, सर्वत्र वृक्षे न वर्तते संयोगाभावोऽपि, अतः सः अपि अव्याप्यवृत्तिः। यथा तत्र न तथा अत्रापि भवतु। दोषः अव्याप्यवृत्तिः, सम्पूर्णं काव्यं व्याप्य दोषः न वर्तते। कुत्रचित् अंशे एव यत्किञ्चित् अंशावच्छेदेन दोषः वर्तते,
किञ्चिदंशावच्छेदेन दोषः नास्ति। यदंशावच्छेदेन दोषः वर्तते तस्मिन् अंशे सः दोषः काव्यत्वव्याघातकः। यस्मिन् अंशे दोषो नास्ति तस्मिन् अंशे काव्यत्वम् अस्तु। अतः एकमेव वाक्यं श्लोकवाक्यं केनचिदंशेन दोषवत् अतः न काव्यं, केनचिदंशेन दोषाभाववत् अतः काव्यम् इति उच्यताम् इति पूर्वपक्षिणाम् आशयं गृहीत्वा तत् खण्डयन्ति इदानीं ग्रन्थकारः। न च संयोगाभाववान् वृक्षः संयोगी इतिवत्। संयोगाभाववान् वृक्षः शाखावच्छेदेन विहङ्गमसंयोगाभाववान् वृक्षः संयोगी, मूलावच्छेदेन संयोगी इतिवत् अंशभेदेन दोषरहितं दुष्टम् इति व्यवहारे बाधकं नास्ति। अतः अत्र मन्मतेऽपि किमपि बाधकं नास्ति। दुष्टं काव्यम् इति मन्मतेऽपि किमपि बाधकं नास्ति। काव्यं दोषाभाववदंशावच्छेदेन इदं काव्यं, दोषवदंशावच्छेदेन इदं दुष्टम् इति एकमेव वस्तु दुष्टमपि भवति काव्यमपि भवति। यथा एकमेव वस्तु संयोगी अपि भवति संयोगाभाववान् अपि भवति, संयोगवान् संयोगाभाववान् भवति, तथैव एकमेव वस्तु अंशावच्छेदेन अवच्छेदभेदेन अवच्छेदकप्रदेशभेदेन दुष्टं भवेत् काव्यमपि भवेत्, दोषरहितं अतः मन्मतेऽपि बाधकं नास्ति इति त्वया उच्यते चेत् तन्न समीचीनं, न वाच्यं। कुतः न वाच्यं? मूले महीरुहो विहङ्गमसंयोगी न शाखायाम् इति प्रतीतेरिव इदं पद्यं पूर्वार्धे काव्यम् उत्तरार्धे तु न काव्यम् इति स्वरसवाहिनो विश्वजनीन अनुभवस्य विरहात् अव्याप्यवृत्तिताया अपि तस्या योगात् इति। कः पदार्थः अव्याप्यवृत्तिः, कः पदार्थः व्याप्यवृत्तिः इत्यत्र किं प्रमाणं? संयोगः अव्याप्यवृत्तिः इत्यत्र किं प्रमाणं? रूपं कलर् रूपं व्याप्यवृत्ति इत्यत्र किं प्रमाणं? प्रतीतिरेव प्रमाणं। रूपं स्वकीयम् अधिकरणं व्याप्य वर्तते, अतः रूपं व्याप्यवृत्ति। संयोगः स्वकीयम् अधिकरणं संपूर्णं न व्याप्नोति, अव्याप्यैव वर्तते। यत्र संयोगः तत्रैव संयोगाभावः। यस्मिन् पुस्तके मम हस्तसंयोगः तत्रैव पुस्तके अंशान्तरावच्छेदेन मम हस्तस्य संयोगाभावः। अतः प्रतीतिरेव तत्र प्रमाणं भवति कस्य व्याप्यवृत्तित्वं कस्य अव्याप्यवृत्तित्वम् इत्यत्र। संयोगस्य अव्याप्यवृत्तितायां प्रतीतिः वर्तते। कीदृशी प्रतीतिः इति प्रतीतिम् अभिलापयन्ति ग्रन्थकाराः। मूले महीरुहो विहङ्गमसंयोगी न शाखायां। महीरुहः नाम वृक्षः, वृक्षे मूलावच्छेदेन विहङ्गमसंयोगः वर्तते, अतः मूले मूलावच्छेदेन महीरुहः वृक्षः विहङ्गमसंयोगी पक्षिसंयोगी, पक्षिसंयोगाधिकरणं न शाखायां, शाखावच्छेदेन अयमेव महीरुहः वृक्षः विहङ्गमसंयोगाभाववान् इति एकस्मिन्नेव अधिकरणे वृक्षरूपे संयोगं संयोगाभावं च इयं प्रतीतिः साधयति। अतः इयं प्रतीतिः संयोगस्य स्वाभावसामानाधिकरण्ये प्रमाणं, तन्नाम अव्याप्यवृत्तितायां प्रमाणं। स्वाभावसामानाधिकरण्यं नाम अव्याप्यवृत्तित्वम्, अव्याप्यवृत्तित्वं नाम स्वाभावसामानाधिकरण्यम्। स्वस्य अभावेन सह एकस्मिन् अधिकरणे वर्तते, अव्याप्य वर्तते इत्यत्र प्रतीतिरेव प्रमाणं। तथैव अत्रापि इदं पद्यं पूर्वार्धे काव्यम् उत्तरार्धे न काव्यम् इति प्रतीतिः यदि स्यात् प्रामाणिकानां, तर्हि दोषस्यापि अव्याप्यवृत्तित्वम् अङ्गीकर्तुं शक्येत। परन्तु एतादृशी प्रतीतिरेव कस्यापि नास्ति बुधस्य। मम अस्ति इति त्वया उच्यते चेत् सर्वस्य नास्ति। स्वरसवाहिनः विश्वजनीन अनुभवस्य विरहात्। कस्यचित् लाक्षणिकी अथवा आरोपरूपा प्रतीतिः स्यादपि, परन्तु स्वरसवाहिनी एतादृशी प्रतीतिः न भवति, स्वारसिकी एतादृशी प्रतीतिः न भवति। अतः स्वरसवाहिनः विश्वजनीन अनुभवस्य विरहात् अव्याप्यवृत्तिता अपि
न सम्भवति दोषस्य अव्याप्यवृत्तितायाः अपि दोषस्य अयोगात्। नाम दोषस्य अव्याप्यवृत्तितायाः अपि अयोगात्। इदानीं किं जातम् एतावता? दोषः अव्याप्यवृत्तिः न इति उक्तं। कुतः? यतः दोषस्य अव्याप्यवृत्तितायां प्रमाणं नास्ति, प्रतीतिरूपं प्रमाणं नास्ति। अव्याप्यवृत्तिः न भवति चेत् दोषः अव्याप्यवृत्तिः न भवति चेत् दुष्टं काव्यम् इति व्यवहारः बाधितः स्यात् तव मते। यः दोषाभाववन्तौ शब्दार्थौ काव्यम् अङ्गीकरोति, दोषाभाववत् शब्दार्थौ काव्यम् इत्यङ्गीकरोति, तन्मते दुष्टं काव्यम् इति व्यवहारस्य बाधः स्यात्। दोषाभाववति शब्दे दोषाभाववत् शब्दार्थयोः दोषविधानं करोति इदं वाक्यं। दुष्टं काव्यं नाम दोषाभाववत् शब्दार्थौ, तत्र दुष्टम् इति पदेन दोषविधानं क्रियते। अतः दोषाभाववति दोषविधानात् अयं व्यवहारः दुष्टं काव्यम् इति व्यवहारः बाधितः स्यात् तव मते। तस्य बाधस्य परिहाराय काव्याभासे काव्यपदव्यवहार्यत्वं लक्षणया उपपादनीयम् इति महान् क्लेशः। अतः त्वन्मतापेक्षया मन्मते लाघवं वर्तते। प्रामाणिकैः यत्र काव्यपदव्यवहारः क्रियते तत्र सर्वत्रापि काव्यपदमुख्यार्थता एव वर्तते इति मन्मतमेव समीचीनम् इति एतावता उक्तम्। इदानीं गुणानाम् अलङ्काराणां च पुनः प्रवेशः शरीरघटकत्वं न सम्भवति इति इदानीं वदन्ति। शब्दार्थो काव्यशरीरम् इति प्राचां मतं। शब्दार्थघटकाः के भवन्ति इति इदानीं विचारणीयम्। शरीरघटकाः धर्माः के? आत्मधर्माः शरीरे सन्ति इति वक्तुं न शक्यते। आरोपिताः अपि धर्माः शरीरघटकाः भवन्ति इति वक्तुं न शक्यते। उपलक्षणानां विशेषणत्वं न सम्भवति। तदेव इदानीम् उच्यते। हारादिवत् उपस्कारकाणां गुणानां शौर्यादिवत् आत्मधर्माणां गुणानां हारादिवत् उपस्कारकाणाम् अलङ्काराणां च शरीरघटकत्व अनुपपत्तेश्च शरीरत्वेन अभिमतयोः शब्दार्थयोः सालङ्कारत्वं सगुणत्वं न वक्तुं शक्यते। यतः गुणविशिष्टत्वम् आत्मनः एव भवन्मते प्राचीनानां मते। यद्यपि रसगङ्गाधरकारमते सगुणत्वं शब्दार्थयोरपि अस्ति, परन्तु प्राचां मते सगुणत्वम् आत्मनः एव। आत्मा एव रसः एव सगुणः, रसधर्मत्वमेव गुणानाम्। अतः सगुणत्वं रसरूप आत्मधर्मः। तादृशसगुणत्वं शब्दार्थयोः न वक्तव्यं। परम्परया उच्यते चेत् तत्र सः सम्बन्धः परम्परासम्बन्धः अप्रामाणिकः। किञ्च उपलक्षणीभूतानाम् उपस्कारकाणाम् अलङ्काराणां शरीरघटकत्वं शरीरविशेषणत्वं न वक्तव्यम् इति एतावता मम्मटाचार्याणां यत् लक्षणं तस्य टीकाकारैः यादृशानि व्याख्यानानि कृतानि तदादाय अयं सः पक्षः तेषां पक्षः परिशीलितः विमृष्टः। इतः परं साहित्यदर्पणस्य यल्लक्षणं वाक्यं रसात्मकं काव्यम् इति तस्य इदानीं विमर्शः करिष्यते। सः विमर्शः वयं अस्माभिः श्वः एव द्रक्ष्यते। एतावता अहं विरमामि। स्मृतापि तरुणातपं करुणया हरन्ति नृणाम् अभङ्गुरतनुत्विषां वलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी।